सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। अन्तरङ्गसंस्कारः। कदाचित् कश्चन धान्यवणिक् चर्मवणिक् च वस्तूनां क्रयणाय नगरं गच्छन्तौ आस्ताम्। मध्ये मार्गे श्रमनिवारणाय ताभ्यां कश्चन आश्रमः प्रविष्टः। तत्रत्यः सन्न्यासी तौ स्वागतीकृत्य भोजनादिकं दत्तवान्। धान्यवणिजे कुटीरस्य अन्तः, चर्मवणिजे बहिः च भोजनं दत्तं तेन। भोजनादिकं समाप्य तौ वणिजौ प्रयाणम् अनुवर्तितवन्तौ। वाणिज्यं समाप्य प्रत्यागमनावसरे अपि ताभ्यां सह एव आश्रमः गतः। एतदवसरे सन्न्यासी चर्मवणिजम् अन्तः, धान्यवणिजं बहिः च उपवेश्य भोजनं परिवेशितवान्। भोजनस्य अनन्तरं धान्यवणिक् अपृच्छत्, पूर्वतनमेलनावसरे भोजनाय अहम् अन्तः उपवेशितः आसम्। इदानीं तत्र भवतः व्यवहारः अन्यविधिः दृश्यते, एवं किमर्थम् इति। तदा सन्न्यासी अवदत्, मया भवतोः बाह्यस्वरूपं न दृष्टम् एव, अपि तु अन्तरङ्गस्वरूपं दृष्टम्। अन्तरङ्गस्वरूपभेदः एव सत्कारभेदस्य कारणम् इति। आवयोः अन्तरङ्गे कः भेदः लक्षितः तत्र भवता इति सकुतूहलेन अपृच्छत् चर्मवणिक्। तदा सन्न्यासी पुनः अवदत्, इतः क्रयणार्थं गमनावसरे भवतः मनसि भावः आसीत् यत् नगरे क्षामः दृश्यताम्, तत्कारणतः प्राणिनां मरणम् आधिक्येन जायताम् इति। किन्तु तदवसरे धान्यवणिजः मनसि चिन्तनम् आसीत् यत् यत्र अहं गमिष्यामि तत्र धान्यसमृद्धिः भवतु, येन धान्यस्य मूल्यम् अल्पं स्यात् इति। अतः सच्चिन्तनं कृतवते अन्तः, दुश्चिन्तनं कृतवते बहिः च उपवेशनाय व्यवस्था कल्पिता मया इति। इदानीं किमर्थं तद्विपरीतः व्यवहारः कृतः पृष्टवान् धान्यवणिक्। धान्यं क्रीत्वा प्रत्यागमनावसरे भवतः मनसि भावः आसीत् यत्र अहं गच्छेयं तत्र क्षामः भवतु, येन मम धान्यम् अधिकमूल्येन विक्रीयेत इति। चर्मवणिजः मनसि भावः आसीत् यत्र अहं गच्छेयं तत्र जनाः धनसम्पन्नाः भवन्तु, येन ते मया निर्मितानि चर्मवस्तूनि आधिक्येन क्रीणीयुः इति। एवं जनानाम् अभ्युदयं चिन्तितवते अन्तः, जनानां हानिं चिन्तितवते बहिः च उपवेशनाय व्यवस्था उपकल्पिता मया। यादृशः अन्तरङ्गसंस्कारः तादृशं गौरवम्। जीवने अन्तरङ्गसंस्कारः एव मुख्यः भवति, न तु बाह्यं स्वरूपम् इति विवृतवान् सन्न्यासी।